శ్రీగణేశాయ నమః. శ్రీసరస్వత్యై నమః. శ్రీగురుభ్యో నమః. శ్రీమన్నారాయణీయం 41వ దశకం. శ్రీమన్నారాయణీయం 140 దశకం. పూతనాదహనం తథా కృష్ణలాలనాహ్లాదం. వ్రజేశ్వరః శౌరివచో నిశమ్య समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य किञ्चित् पदार्थं शरणं गतस्त्वाम्. व्रजेश्वरः शौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य किञ्चित् पदार्थं शरणं गतस्त्वाम्. व्रजेश्वरः शौरिवचो निशम्य समाव्रजन्नध्वनिभीतचेताः निष्पिष्टनिःशेषतरुं निरीक्ष्य किञ्चित् पदार्थं शरणं गतस्त्वाम्. निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पातितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुटारकृत्तम्. निशम्य गोपी वचनादुदन्तं सर्वेऽपि गोपा भयविस्मयान्धाः त्वत्पादितं घोरपिशाचदेहं देहुर्विदूरेऽथ कुटारकृत्तम्. त्वत्पीतपूतस्तनतच्छरीरात् समुच्छलन्नुच्छतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथ वेति. त्वत्पीतपूतस्तनतच्छरीरात् समुच्छलन्नुच्छतरो हि धूमः शङ्कामधादागरवः किमेषः किं चान्दनो गौल्गुलवोऽथ वेति. मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम्. मदङ्गसङ्गस्य फलं न दूरे क्षणेन तावद्भवतामपि स्यात् इत्युल्लपन्वल्लवतल्लजेभ्यः त्वं पूतनामातनुथाः सुगन्धिम्. चित्रं पिशाच्या नहतः कुमारः चित्रं पुरैवा कथिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत्. चित्रं पिशाचा नहतः कुमारः चित्रं पुरैवा कथिशौरिणेदम् इति प्रशंसन् किल गोपलोको भवन्मुखालोकरसेऽन्यमाङ्क्षीत्. दिने दिनेऽथ प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजेयं भवन्निवासादयिवासुदेवा प्रमोदसान्द्रः परितो विरेजे. दिने दिनेऽथ प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजेयं भवन्निवासादयिवासुदेवा प्रमोदसान्द्रः परितो विरेजे. दिने दिनेऽथ प्रतिवृद्धलक्ष्मीः अक्षीणमाङ्गल्यशतो व्रजेयं भवन्निवासादयिवासुदेवा प्रमोदसान्द्रः परितो विरेजे. गृहेषु ते कोमलरूपहासा मिथः कथा सङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन्. गृहेषु ते कोमलरूपहासा मिथः कथा सङ्कुलिताः कमन्यः वृत्तेषु कृत्येषु भवन्निरीक्षा समागताः प्रत्यहमत्यनन्दन्. अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन एह्येहि मामित्युपसार्य पाणिं त्वयीश किं किं न कृतं वधूभिः. अहो कुमारो मयि दत्तदृष्टिः स्मितं कृतं मां प्रतिवत्सकेन एह्येहि मामित्युपसार्य पाणिं त्वयीश किं किं न कृतं वधूभिः.
भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलं वितुलामलासीः भवद्वपुस्पर्शनकौतुकेन करात्करं गोपवधूजनेन नीतस्त्वमाताम्रसरोजमाला व्यालं विलोलं बतुलामलासीः निपाययन्ती स्तनमङ्कगं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कतमां न भेजे सतादृशः पाहि हरे गदान्मां निपाययन्ती स्तनमङ्कगं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कतमां न भेजे सतादृशः पाहि हरे गदान्मां निपाययन्ती स्तनमङ्कगं त्वां विलोकयन्ती वदनं हसन्ती दशां यशोदा कतमां न भेजे सतादृशः पाहि हरे गदान्मां नारायण अखिलगुरो भगवन्नमस्ते इति 140 समाप्तं। श्रीहरये नमः। सर्वं శ్రీకృష్ణార్పణమస్తు। ఈ నారాయణీయంలోని దశకాలు ఇంకా వినాలనుకుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ అమూల్యమైనటువంటి అభిప్రాయాలను కామెంట్ రూపంలో తెలియచేయండి. ధన్యవాదాలు.